अष्टाविंशः सर्गः। सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्य प्रियमप्रियार्ता सीता वितत्रास यथा वनान्ते सिंहाभिपन्ना गजराजकन्या। सा राक्षसी मध्यगता च भीरुर्वाग्भिर्भृशन्द्रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललापसीता। सत्यं बतेदं प्रवदन्ति लोके नाकालमृत्युर्भवतीति सन्तः यत्राहमेवं परिभर्त्स्यमाना जीवामि दीना क्षणमप्यपुण्या। सुखाद्विहीनं बहुदुःखपूर्णमिदं तु नूनं हृदयं स्थिरं मे विशीर्यते यन्न सहस्रधाद्य वज्राहतं शृङ्गमिवाचलस्य। नैवास्ति दोषो मम नूनमत्र वध्याहमस्या प्रियदर्शनस्य भावन्न चास्याहमनुप्रदातुमलं द्विजो मन्त्रमिवाद्विजाय। नूनं ममाङ्गान्यचिरादनार्यः शस्त्रैश्चितैश्छेत्स्यति राक्षसेन्द्रः तस्मिन्न नागच्छति लोकनाथे गर्भस्थजन्तोरिव शल्यकृन्तः। दुःखं बतेदं मम दुःखिताय मासौ चिरायाधिगमिष्यतो द्वौ बद्धस्य वध्यस्य तथा निशान्ते राजापराधादिवतस्करस्य। हा राम हा लक्ष्मण हा सुमित्रे हा राम मातः सह मे जनन्या। एषा विपद्याम्यहमल्पभाग्या महार्णवेनौरिव मूढवाता। तरस्विनौ धारयतां मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्रौ। नूनं विशस्तौ मम कारणात्तौ सिंहर्षभौ द्वाविववैद्युतेन। नूनं स कालो मृगरूपधारी मामल्पभाग्यान् लुलुभे तदानीं। यत्रार्यपुत्रं विससर्जमूढा रामानुजं लक्ष्मणपूर्वजं च। हा राम सत्यव्रतदीर्घबाहो हा पूर्णचन्द्रप्रतिमानवक्त्र हा जीवलोकस्य हितः प्रियश्च वध्यान्न मां वेत्सि हि राक्षसानाम्। अनन्यदैवत्वमियं क्षमा च भूमौ च शय्या नियमश्च धर्मे। पतिव्रतात्वं विफलं ममेदं कृतं कृतघ्नेष्विव मानुषाणाम्। मोघो हि धर्मश्चरितो मयायं तथैकपत्नीत्वमिदं निरर्थम्। या त्वान्न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निराशा। पितुर्निर्देशन्नियमेन कृत्वा वनान्निवृत्तश्चरितव्रतश्च। स्त्रीभिस्तु मन्ये विपुले क्षणाभिस्त्वं रंस्यसेवीतभयः कृतार्थः। अहं तु राम त्वयि जातकामा चिरं विनाशाय निबद्धभावा। मोघं चरित्वाथ तपोव्रतञ्च त्यक्ष्यामि धिग्जीवितमल्पभाग्याम्। सा जीवितं क्षिप्रमहं त्यजेयं विषेण शस्त्रेण शितेन वापि।
विषस्य दाता न हि मेऽस्ति कश्चिच्छस्त्रस्य वा वेश्मनि राक्षसस्य इतीव देवी बहुधा विलप्य सर्वात्मना राममनुस्मरन्ति प्रवेपमाना परिशुष्कवक्त्रा नगोत्तमं पुष्पितमाससाद सा शोकतप्ता बहुधा विचिन्त्य सीताथ वेण्युद्ग्रथनं गृहीत्वा उद्बुद्ध्य वेण्युद्ग्रथनेन शीघ्रम् अहं गमिष्यामि यमस्य मूलम् उपस्थिता सा मृदु सर्वगात्री शाखां गृहीत्वाथ नगस्य तस्यास्तु रामं प्रविचिन्तयन्त्या रामानुजन्स्वञ्च कुलं शुभाङ्ग्याः शोकानिमित्तानि तथा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूवुः पुरापि सिद्धान्युपलक्षितानि इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 28 सर्गः 29 सर्गः तथागतान्तां व्यथितामनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रियाजुष्टमिवोपजीविनः तस्याः शुभं वाममरालपक्ष्म राजीवृतं कृष्णविशालशुक्लं प्रास्पन्दतैकन्नयनं सुकेश्या मीनाहतं पद्ममिवाभिताम्रम् भुजश्च चार्वञ्चितपीनवृत्तः परार्थ्यकालागरुचन्दनार्हः अनुत्तमेनाध्युषितः प्रियेण चिरेण वामः समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनस्तयोर्द्वयोः संहतयोः सुजातः प्रस्पन्दमानः पुनरूरुरस्य रामं पुरस्तात् स्थितमाचचक्षे शुभं पुनर्हेमसमानवर्णमीषद्रजोध्वस्तमिवामलाक्ष्याः वासस्थितायाः शिखराग्रदन्त्याः किञ्चित्परिस्रंसतचारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रूः सम्बोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्याः पुनर्बिम्बफलाधरोष्ठं स्वक्षिभ्रुकेशान्तमरालपक्ष्म वक्त्रं बभासे सितशुक्लदंष्ट्रं राहोर्मुखाच्चन्द्र इव प्रमुक्तः सा वीतशोकाव्यपनीततन्द्री शान्तज्वरा हर्षविबुद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुना रात्रिरिवोदितेन इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 29 सर्गः 30 सर्गः हनुमानपि विक्रान्तः सर्वं शुश्रावतत्वतः सीतायास्त्रिजटायाश्च राक्षसीनां च तर्जनम् अवेक्षमाणस्तां देवीं देवतामिव नन्दने ततो बहुविधां चिन्तां चिन्तयामास वानरः यां कपीनां सहस्राणि सुबहून्ययुतानि च
दिक्षु सर्वासु मार्गन्ते सेयमासादिता मया चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षत गूढेन चरता तावदवेक्षितमिदं मया राक्षसानां विशेषश्च पुरी चेयमवेक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च युक्तं तस्याप्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम्येनां पूर्णचन्द्रनिभाननाम् अदृष्टदुःखां दुःखार्तां दुःखस्यान्तमगच्छतीं यद्यप्यहमिमां देवीं शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत् गते हि मयि तत्रेयं राजपुत्री यशस्विनी परित्राणमविन्दन्ति जानकी जीवितं त्यजेत् मया च स महाबाहुः पूर्णचन्द्रनिभाननः समाश्वासयितुं न्याय्यः सीतादर्शनलालसः निशाचरीणां प्रत्यक्षमनर्हञ्चाभिभाषितं कथन्नु खलु कर्तव्यमिदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितं रामश्च यदि पृच्छेन्मां किं मां सीता ब्रवीद्वचः किमहं तं प्रतिब्रूयामसम्भाष्य सुमध्यमाम् सीतासन्देशरहितं मामितस्त्वरया गतं निर्दहेदपि काकुत्स्थः क्रुद्धस्तीव्रेण चक्षुषा यदि चोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति अन्तरं त्वहमासाद्य राक्षसीनामिह स्थितः शनैराश्वासयिष्यामि सन्तापबहुलामिमाम् अहं त्वतितनुश्चैव वानरश्च विशेषतः वाचञ्चोदाहरिष्यामि मानुषीमिह संस्कृताम् यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति वानरस्य विशेषेण कथं स्यादभिभाषणम् अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत् मया सान्त्वयितुं शक्या नान्यथेयमनिन्दिता सेयमालोक्य मे रूपं जानकी भाषितं तथा रक्षोभिस्त्रासिता पूर्वं भूयस्त्रासङ्गमिष्यति ततो जातपरित्रासा शब्दं कुर्यान्मनस्विनी जानमाना विशालाक्षी रावणं कामरूपिणं सीतया च कृते शब्दे सहसा राक्षसी गणाः नानाप्रहरणो घोरः समेयादन्तकोपमः ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वधे च ग्रहणे चैव कुर्युर्यत्नं यथा बलं गृह्य शाखाः प्रशाखाश्च स्कन्धाश्चोत्तमशाखिनां दृष्ट्वा विपरिधावन्तं भवेयुर्भयशङ्किताः
मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृताननाः ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने ते शूलशक्तिनिस्त्रिंशविविधायुधपाणयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्वेगकारणात् समृद्धस्तैस्तु परितो विधमन् रक्षसां बलं शक्नुयान्न तु सम्प्राप्तुं परं पारं महोदधेः मां वा गृह्णीयुराप्लुत्य बहवः शीघ्रकारिणः स्यादियञ्चागृहीतार्था मम च ग्रहणं भवेत् हिंसाभिरुचयो हिंस्युरिमां वाजनकात्मजां विपन्नं स्यात्ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नान्यं पश्यामि रामस्य साहाय्यं कार्यसाधने विमृशंश्च न पश्यामि यो हते मयि वानरः शतयोजनविस्तीर्णं लङ्घयेत महोदधिं कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्ष्यामि सम्प्राप्तुं परं पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयं कार्यं कुर्यात् प्राज्ञः ससंशयम् प्राणत्यागश्च वैदेह्या भवेदनभिभाषणे एष दोषो महान् हि स्यान्मम सीताभिभाषणे भूताश्चार्था विनश्यन्ति देशकालविरोधिताः विक्लबन्धूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यन्न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयान्नो द्विजेतवा इति सञ्चिन्त्य हनुमांश्चकारमतिमान् मतिं राममक्लिष्टकर्माणं सुबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतमानसाम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रब्रुवन् गिरम् श्रद्धास्यति यथा हीयं तथा सर्वं समादधे इति स बहुविधं महानुभावो जगति पतेः प्रमदामवेक्षमाणः मधुरमवितथं जगादवाक्यं द्रुमविटपान्तरमास्थितो हनुमान्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 30 सर्गः। 31 सर्गः। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः
संश्रवे मधुरं वाक्यं वैदेह्याव्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन्महायशाः। राजर्षीणां गुणश्रेष्ठस्तपसाचर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले। अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः। पार्थिवव्यञ्जनैर्युक्तः पृथुश्रीः पार्थिवर्षभः। पृथिव्यां चतुरन्तायां विश्रुतः सुखदः सुखी। तस्य पुत्रः प्रियो ज्येष्ठस्ताराधिपनिभाननः। रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मताम्। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। रक्षिता जीवलोकस्य धर्मस्य च परन्तपः। तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनम्। तेन तत्र महारण्ये मृगयां परिधावता राक्षसानि हताः शूरा बहवः कामरूपिणः। जनस्थानवधं श्रुत्वा हतौ च खरदूषणौ ततस्त्वमर्षापहृता जानकी रावणेन तु। वञ्चयित्वा वने रामं मृगरूपेण मायया समार्गमाणस्तां देवीं रामः सीतामनिन्दिताम्। आससादवने मित्रं सुग्रीवन्नाम वानरम्। ततः सवालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत्कपिराज्यं तत्सुग्रीवाय महाबलः। सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः। दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः। अहं सम्पाति वचनाच्छतयोजनमायतम् अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः। यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम्। अश्रौषं राघवस्याहं सेयमासादिता मया। विररामैव मुक्त्वासौ वाचं वानरपुङ्गवः। जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता। ततः सा वक्रकेशान्ता सुकेशीकेशसंवृतम् उन्नम्य वदनं भीरुशिंशुपावृक्षमैक्षत। निशम्य सीता वचनं कपेश्च दिशश्च सर्वाः प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति। सातिर्यगूर्ध्वं च तथाप्यधस्तान्निरीक्षमाणा तमचिन्त्य बुद्धिं। ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्थम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 31 सर्गः। 32 सर्गः। ततः शाखान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रं विद्युत्सङ्घातपिङ्गळम्। सा ददर्श कपिं तत्र प्रश्रितं प्रियवादिनं
फुल्लाशोकोत्कराभासं तप्तचामीकरेक्षणं मैथिली चिन्तयामास विस्मयं परमं गता। अहो भीममिदं रूपं वानरस्य दुरासदं दुर्निरीक्ष्यमिति ज्ञात्वा पुनरेव मुमोहसा। विललापभृशं सीता करुणं भयमोहिता राम रामेति दुःखार्ता लक्ष्मणीति च भामिनी। रुरोद बहुधा सीता मन्दं मन्दस्वरा सती। सा तं दृष्ट्वा हरिश्रेष्ठं विनीतवदुपस्थितं मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी। सा वीक्षमाणा पृथुभुग्नवक्त्रं शाखामृगेन्द्रस्य यथोक्तकारं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं बुद्धिमतां वरिष्ठं। सा तं समीक्ष्यैव भृशं विसंज्ञा गतासु कल्पेन बभूव सीता। चिरेण संज्ञां प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा। स्वप्ने मयायं विकृतोऽद्य दृष्टः शाखामृगः शास्त्रगणैर्निषिद्धः। स्वस्त्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः। स्वप्नोऽपि नायन्न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः। सुखं हि मे नास्ति यतोऽस्मि हीना तेनेन्दुपूर्णप्रतिमाननेन। रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव। तस्यानुरूपाञ्च कथां तदर्थमेवं प्रपश्यामि तथा शृणोमि। अहं हि तस्याद्य मनोभवेन सम्पीडिता तद्गतसर्वभावा। विचिन्तयन्ती सततं तमेव तथैव पश्यामि तथा शृणोमि। मनोरथस्यादिति चिन्तयामि तथापि बुद्ध्या च वितर्कयामि। किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपश्च वदत्ययं माम्। नमोऽस्तु वाचस्पतये सवज्रिणे स्वयंभुवे चैव हुताशनाय च। अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 32 सर्गः। 33 सर्गः। सोऽवतीर्यद्रुमात्तस्माद्विद्रुमप्रतिमाननः विनीतवेषः कृपणः प्रणिपत्योपसृत्य च। तामब्रवीन्महातेजा हनुमान्मारुतात्मजः। शिरस्यञ्जलिमाधाय सीतां मधुरया गिरा। कानुपद्मपलाशाक्षी क्लिष्टकौशेयवासिनी। द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिते। किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजं। पुण्डरीकपलाशाभ्यां विप्रकीर्णमिवोदकम्। सुराणामसुराणां वा नागगन्धर्वरक्षसां यक्षाणां किन्नराणां वा का त्वं भवसि शोभने। का त्वं भवसि रुद्राणां मरुतां वा वरानने। वसूनां हि वरारोहे
देवता प्रतिभासि मे किन्नु चन्द्रमसाहीना पतिता विबुधालयात् रोहिणी ज्योतिषां श्रेष्ठा श्रेष्ठा सर्वगुणान्विता का त्वं भवसि कल्याणी त्वमनिन्दितलोचने कोपाद्वा यदि वा मोहाद्भर्तारमसि ते क्षणे वसिष्ठं कोपयित्वा त्वं नासि कल्याण्यरुन्धते को नु पुत्रः पिता भ्राता भर्ता वा ते सुमध्यमे अस्माल्लोकादमुं लोकं गतं त्वमनुशोचसि रोदनादतिनिश्वासाद्भूमिसंस्पर्शनादपि न त्वां देवीमहं मन्ये राज्ञः संज्ञावधारणात् व्यञ्जनानि च ते यानि लक्षणानि च लक्षये महिषी भूमिपालस्य राजकन्यासि मे मता रावणेन जनस्थानाद्बलादपहृता यदि सीता त्वमसि भद्रन्ते तन्ममाचक्ष्वपृच्छतः यथा हि तव वैदैन्यं रूपं चाप्यतिमानुषं तपसा चान्वितो वेषस्त्वं राममहिषी ध्रुवं सा तस्य वचनं श्रुत्वा रामकीर्तनहर्षिता उवाच वाक्यं वैदेही हनुमन्तं द्रुमाश्रितं पृथिव्यां राजसिंहानां मुख्यस्य विदितात्मनः स्नुषा दशरथस्याहं शत्रुसैन्यप्रतापिनः दुहिता जनकस्याहं वैदेहस्य महात्मनः सीता च नाम्नाहं भार्या रामस्य धीमतः समाद्वादश तत्राहं राघवस्य निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनी तत्र त्रयोदशे वर्षे राज्येनेक्ष्वाकुनन्दनम् अभिषेचयितुं राजा सोपाध्यायः प्रचक्रमे तस्मिन् सम्भ्रियमाणे तु राघवस्याभिषेचने कैकेयी नाम भर्तारं देवी वचनमब्रवीत् न पिबेयन्न खादेयं प्रत्यहं मम भोजनम् एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते यत्तदुक्तं त्वया वाक्यं प्रीत्या नृपतिसत्तम तच्चेन्न वितथं कार्यं वनं गच्छतु राघवः स राजा सत्यवाग्देव्या वरदानमनुस्मरन् मुमोहवचनं श्रुत्वा कैकेय्याः क्रूरमप्रियं ततस्तु स्थविरो राजा सत्ये धर्मे व्यवस्थितः ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाचत स पितुर्वचनं श्रीमानभिषेकात् परं प्रियं मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान् दद्यान्न प्रतिगृह्णीयान्न ब्रूयात् किञ्चिदप्रियम् अपि जीवितहेतोर्वा रामः सत्यपराक्रमः स विहायोत्तरीयाणि महार्हाणि महायशाः विसृज्य मनसा राज्यं जनन्यैमान् समादिशत् साहन्तस्याग्रतस्तूर्णं प्रस्थिता वनचारिणी न हि मे तेन हीनाय वासस्वर्गेऽपि रोचते प्रागेव तु महाभागः सौमित्रिर्मित्रनन्दनः
पूर्वजस्यानुयात्रार्थे द्रुमचीरैरलङ्कृतः ते वयं भर्तुरादेशं बहुमान्यदृढव्रताः प्रविष्टा स्म पुरा दृष्टं वनं गम्भीरदर्शनं वसतो दण्डकारण्ये तस्याहममितौजसः रक्षसापहृता भार्या रावणेन दुरात्मना 2 मासौ तेन मे कालो जीवितानुग्रहः कृतः ऊर्ध्वन्द्वाभ्यां तु मासाभ्यां ततस्त्यक्ष्यामि जीवितम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 33 सर्गः 34 सर्गः तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूथपः दुःखाभिभूतायाः सान्त्वमुत्तरमब्रवीत् अहं रामस्य सन्देशाद्देवि दूतस्तवागतः वैदेहि कुशली रामस्त्वाञ्च कौशलमब्रवीत् यो ब्राह्ममास्त्रं वेदांश्च वेदविदां वरः सत्त्वान् दाशरथी रामो देवि कौशलमब्रवीत् लक्ष्मणश्च महातेजा भर्तुस्तेऽनुचरः प्रियः कृतवान् शोकसन्तप्तः शिरसा तेऽभिवादनं सातयोः कुशलं देवी निशम्य नरसिंहयोः प्रीतिसंहृष्टसर्वाङ्गी हनुमन्तमथाब्रवीत् कल्याणी बत गाथेयं लौकिकी प्रतिभाति मा एति जीवन्तमानन्दो नरं वर्षशतादपि तया समागते तस्मिन् प्रीतिरुत्पादिताद्भुता परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियूथपः सीतायाः शोकदीनायाः समीपमुपचक्रमे यथा यथा समीपं स हनुमानुपसर्पति तथा तथा रावणं सा तं सीता परिशङ्कते अहो धिग्दुष्कृतमिदं कथितं हि यदस्य मे रूपान्तरमुपागम्य स एवायं हि रावणः तामशोकस्य शाखान् सा विमुक्त्वा शोककर्षिता तस्यामेवानवद्याङ्गी धरण्यां समुपाविशत् हनुमानपि दुःखार्तां तां दृष्ट्वा भयमोहिताम् अवन्दतमहाबाहुस्ततस्तां जनकात्मजां सा चैनं भयवित्रस्ता भूयो नैवाभ्युदैक्षत तं दृष्ट्वा वन्दमानन्तु सीता शशिनिभानना अब्रवीद्दीर्घमुच्छ्वस्य वानरं मधुरस्वरा मायां प्रविष्टो मायावी यदि त्वं रावणस्वयम् उत्पादयसि मे भूयः सन्तापं तन्न शोभनम् स्वं परित्यज्य रूपं यः परिव्राजकरूपधृत जनस्थाने मया दृष्टस्त्वं स एवासि रावणः उपवासकृशान्दीनां कामरूपनिशाचर सन्तापयसि मां भूयः सन्तप्तां तन्न शोभनम् अथवा नैतदेवं हि यन्मया परिशङ्कितं मनसो हि मम प्रीतिरुत्पन्ना तव दर्शनात् यदि रामस्य दूतस्त्वमागतो भद्रमस्तु ते
पृच्छामि त्वां हरिश्रेष्ठ प्रिया रामकथा हि मे। गुणान् रामस्य कथय प्रियस्य मम वानर। चित्तं हरसि मे सौम्य नदीकूलं यथारयः। अहो स्वप्नस्य सुखता याहमेवं चिराहृता। प्रेषितन्नाम पश्यामि राघवेण वनौकसं। स्वप्नेऽपि यद्यहं वीरं राघवं सह लक्ष्मणं। पश्येयन्नावसीदेयं स्वप्नोऽपि मम मत्सरे। नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरम्। न शक्योऽभ्युदयः प्राप्तुं प्राप्तश्चाभ्युदयो मम। किन्नु स्याच्चित्तमोहोऽयं भवेद्वातगतिस्त्वियम्। उन्मादजो विकारो वा स्यादियं मृगतृष्णिका। अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः। सम्बुध्ये चाहमात्मानमिमं चापि वनौकसम्। इत्येवं बहुधा सीता सम्प्रधार्य बलाबलं। रक्षसां कामरूपत्वान्मेने तं राक्षसाधिपम्। एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा। न प्रतिव्याजहाराथ वानरञ्जनकात्मजा। सीतायाश्चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः। श्रोत्रानुकूलैर्वचनैस्तदा तं सम्प्रहर्षयत्। आदित्य इव तेजस्वी लोककान्तः शशी यथा। राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा। विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः। सत्यवादी मधुरवाग्देवो वाचस्पतिर्यथा। रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान्। स्थानक्रोधः प्रहर्ता च श्रेष्ठो लोके महारथः। बाहुच्छायामवष्टब्धो यस्य लोके महात्मनः। अपकृष्याश्रमपदान् मृगरूपेण राघवम्। शून्ये येनापनीतासि तस्य द्रक्ष्यसि यत्फलम्। न चिराद्रावणं संख्ये यो वधिष्यति वीर्यवान्। रोषप्रमुक्तैरिषुभिर्ज्वलद्भिरिव पावकैः। तेनाहं प्रेषितो दूतस्त्वत्सकाशमिहागतः। त्वद्वियोगेन दुःखार्तः स त्वां कौशलमब्रवीत्। लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः। अभिवाद्य महाबाहुः स त्वां कौशलमब्रवीत्। रामस्य च सखा देवी सुग्रीवो नाम वानरः। राजा वानरमुख्यानां स त्वां कौशलमब्रवीत्। नित्यं स्मरति रामस्त्वां स सुग्रीवः स लक्ष्मणः। दिष्ट्या जीवसि वैदेही राक्षसी वशमागता। न चिराद्द्रक्ष्यसे रामं लक्ष्मणं च महाबलं। मध्ये वानरकोटीनां सुग्रीवं चामितौजसम्। अहं सुग्रीवसचिवो हनुमान् नाम वानरः। प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिं। कृत्वा मूर्ध्निपदन्यासं रावणस्य दुरात्मनः। त्वां द्रष्टुमुपयातोऽहं समाश्रित्य पराक्रमम्। नाहमस्मि तथा देवी यथा मामवगच्छसि।
विशङ्कात्यज्यतामेषा श्रद्धत्स्ववदतो मम। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 34 सर्गः। 35 सर्गः। तान्तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वमिदं मधुरया गिरा। क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः। यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानर तानि भूयः समाचक्ष्व न मां शोकः समाविशेत्। कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं कथमूरु कथं बाहु लक्ष्मणस्य च शंसमे। एवमुक्तस्तु वैदेह्या हनुमान् मारुतात्मजः ततो रामं यथा तत्त्वमाख्यातुमुपचक्रमे। जानन्ति बत दिष्ट्या मां वैदेहि परिपृच्छसि भर्तुः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च। यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षी वदत शृणुतानि मे। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। तेजसादित्यसङ्काशः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। रामो भामिनी लोकस्य चातुर्वर्ण्यस्य रक्षिता मर्यादानां च लोकस्य कर्ता कारयिता च सः। अर्चिष्मानर्चितोत्यर्थं ब्रह्मचर्यव्रते स्थितः साधूनामुपकारज्ञः प्रचारज्ञश्च कर्मणां। राजविद्या विनीतश्च ब्राह्मणानामुपासिता श्रुतवान् शीलसम्पन्नो विनीतश्च परन्तपः। यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः। विपुलांसो महाबाहुः कम्बुग्रीवः शुभाननः गूढजत्रुः सुताम्राक्षो रामो देवि जनैः श्रुतः। दुन्दुभिस्वननिर्घोषस्निग्धवर्णः प्रतापवान् समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः। त्रिस्थिरस्त्रिप्लवम्बश्च त्रिसमस्त्रिषु चोन्नतः त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यशः। त्रिवलीवांस्त्र्यवनतश्चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलश्चतुर्लेखश्चतुष्किष्कुश्चतुस्समः चतुर्दशसमद्वन्द्वश्चतुर्दंष्ट्रश्चतुर्गतिः महोष्ठहनुनासश्च पञ्चस्निग्धोष्टवंशवान्। दशपद्मो दशबृहत्त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुस्त्रिभिर्व्याप्नोति राघवः। सत्यधर्मपरश्रीमान् सङ्ग्रहानुग्रहे रतः
देशकालविभागज्ञः सर्वलोकप्रियं वदः। भ्राता तस्य च द्वैमात्रः सौमित्रिरपराजितः। अनुरागेण रूपेण गुणैश्चैव तथाविधः। तावुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सुकौ विचिन्वन्तौ महीं कृत्स्नामस्माभिरभिसङ्गतौ। त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धरां ददर्शतुर्मृगपतिं पूर्वजेनावरोपितम्। ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनम्। वयं तु हरिराजन्तं सुग्रीवं सत्यसङ्गरं परिचर्यास्महे राज्यात् पूर्वजेनावरोपितम्। ततस्तौ चिरवसनौ धनुः प्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ। स तौ दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः। ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः। तयोः समीपं मामेव प्रेषयामास सत्वरम्। तावहं पुरुषव्याघ्रौ सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः। तौ परिज्ञाततत्त्वार्थौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तन्देशं प्रापितौ पुरुषर्षभौ। निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसल्लापाद्भृशं प्रीतिरजायत। ततस्तौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तन्ततः सान्त्वयामास सुग्रीवन् लक्ष्मणाग्रजः। स्त्रीहेतोर्वालिना भ्रात्रा निरस्तमुरुतेजसा ततस्त्वन्नाशजन् शोकं रामस्याक्लिष्टकर्मणः। लक्ष्मणो वानरेन्द्राय सुग्रीवायन्यवेदयत्। स श्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः तदासीन्निष्प्रभोत्यर्थं ग्रहग्रस्त इवांशुमान्। ततस्त्वद्गात्रशोभीनि रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूथपाः। संहृष्टा दर्शयामासुर्गतिं तु न विदुस्तव। तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्त्यवकीर्णानि तस्मिन् विगतचेतसि। तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितं। पश्यतस्तानि रुदतस्ताम्यतश्च पुनः पुनः प्रादीपयन्दाशरथेस्तानि शोकहुताशनं। शयितं च चिरन्तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रादुत्थापितः पुनः। तानि दृष्ट्वा महाबाहुर्दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे सन्न्यवेदयत्।
स तवादर्शनादार्ये राघवः परितप्यते महता ज्वलता नित्यमग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानमज्ञागारमिवाग्नयः तवादर्शनशोकेन राघवः परिचाल्यते महता भूमिकम्पेन महानिव शिलोच्चयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन्न रतिमाप्नोति त्वामपश्यन् नृपात्मजे स त्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवावुभावकुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं तथा ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वाली युद्धे निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वर्क्षहरिसङ्घानां सुग्रीवमकरोत्पत्तिम् रामसुग्रीवयोरैक्यं देव्येवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमिहागतम् स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दशमहाबलान् आदिष्टावानरेन्द्रेण सुग्रीवेण महौजसा अद्रिराजप्रतीकाशाः सर्वतः प्रस्थिता महीं ततस्ते मार्गमाणा वै सुग्रीववचनातुराः चरन्ति वसुधां कृत्स्नां वयमन्ये च वानराः अङ्गदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलस्त्रिभागबलसंवृतः तेषान्नो विप्रणष्टानां विन्ध्ये पर्वतसत्तमे भृशंशोकपरीतानामहोरात्रगणागताः ते वयं कार्यनैराश्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणास्त्यक्तुं व्यवस्थिताः विचिन्त्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्यपदं देव्याः प्राणास्त्यक्तुं समुद्यताः दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् भृशंशोकार्णवे मग्नः पर्यदेवयदङ्गदः तव नाशं च वैदेही वालिनश्च वधं तथा प्रायोपवेशमस्माकं मरणं च जटायुषः तेषान्न स्वामि सन्देशान्निराशानां मुमूर्षतां कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपादिदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अङ्गदो कथयत्तस्य जनस्थाने महद्वधं रक्षसा भीमरूपेण
त्वामुद्दिश्य यथा तथं जटायुषो वधं श्रुत्वा दुःखितः सोऽरुणात्मजः त्वां शशंस वरारोहे वसन्तीं रावणालये। तस्य तद्वचनं श्रुत्वा सम्पातेः प्रीतिवर्धनम् अङ्गदप्रमुखाः सर्वे ततः सम्प्रस्थिता वयम्। विन्ध्यादुत्थाय सम्प्राप्ताः सागरस्यान्तमुत्तरम् त्वद्दर्शनकृतोत्साहा हृष्टास्तुष्टाः प्लवङ्गमाः। अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीतास्त्वद्दर्शनसमुत्सुकाः। अथाहं हरिसैन्यस्य सागरं प्रेक्ष्य सीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः। लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वञ्च शोकपरिप्लुता। एतत्ते सर्वमाख्यातं यथा वृत्तमनिन्दिते अभिभाषस्व मां देवी दूतो दाशरथेरहं। तं मां रामकृतोद्योगं त्वन्निमित्तमिहागतं सुग्रीवसचिवं देवी बुध्यस्व पवनात्मजम्। कुशली तव काकुत्स्थः सर्वशस्त्रभृतां वरः गुरोराराधने युक्तो लक्ष्मणश्च सुलक्षणः। तस्य वीर्यवतो देवी भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह। मयेयमसहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविचयैषिणा। दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवाभिगमशंसनात्। दिष्ट्या हि मम न व्यर्थं देवि सागरलङ्घनं प्राप्स्याम्यहमिदं दिष्ट्या त्वद्दर्शनकृतं यशः। राघवश्च महावीर्यः क्षिप्रं त्वामभिपत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसाधिपम्। माल्यवान्नाम वैदेही गिरीणामुत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः। स च देवर्षिभिर्दिष्टः पिता मम महाकपिः। तीर्थे नदीपतेः पुण्ये शम्बसादनमुद्धरत्। तस्याहं हरिणः क्षेत्रे जातो वातेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा। विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणाः। अचिराद्राघवो देवी त्वामितो नयिता नघे। एवं विश्वसिता सीता हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैर्दूतं तमवगच्छति। अतुलं च गता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्मभ्यां मुमोचानन्दजञ्जलम्। चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट्। हनुमन्तं कपिं व्यक्तं मन्यते नान्यथेति सा अथोवाच हनूमांस्तामुत्तरं प्रियदर्शना।
एतत्ते सर्वमाख्यातं समाश्वसि हि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सुरे संयतिशम्बसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 35 सर्गः।